என்ன கொடுப்பீங்க? अस्मिन् वर्धमाने प्रभावनामसंवत्सरे उत्तरायणे वसन्तऋतौ प्रथम द्वितीय अयं विविधवासरवसरस्तु स्थिरवासरे एवं विशेषविशिष्टायामस्यां वर्धमानाय द्वितीय अयं समष्टि गोत्रोद्भवस्य नक्षत्र रेवती नक्षत्रे मीनराशिजातस्य शिवकुमारनामधेयस्य यजमानस्य पापयोगः सर्वकुटुम्बयोगः सर्वेषां उत्तरमहर्षिगोत्रोद्भवस्य आश्लेषनक्षत्रे रामचन्द्रनामधेयस्य यजमानस्य पापयोगः सर्वकुटुम्बयोगः सर्वेषां गोत्रोद्भवस्य अपवर्णे नक्षत्रे मेषराशिजातस्य मुत्तुवेलु नामधेयस्य यजमानस्य पापयोगः सर्वकुटुम्बयोगः सर्वेषां गोत्रोद्भवस्य शिवगोत्रोद्भवस्य आश्लेषनक्षत्रे शङ्करनामधेयस्य यजमानस्य पापयोगः सर्वकुटुम्बयोगः अपवर्णे नक्षत्रे मेषराशिजातस्य तमुच्चल्लनामधेयस्य यजमानस्य पापयोगः सर्वकुटुम्बयोगः सर्वेषां गोत्रोद्भवस्य तेम्पल्लगोत्रोद्भवस्य मिथुनराशिजातस्य कार्तिकेयनामधेयस्य यजमानस्य पापयोगः सर्वकुटुम्बयोगः शिवगोत्रोद्भवस्य मिथुनराशिजातस्य गणेशनामधेयस्य यजमानस्य पापयोगः सर्वकुटुम्बयोगः सर्वेषां गोत्रोद्भवस्य कौण्डिन्य गोत्रोद्भवस्य वृश्चिकराशिजातस्य पद्मनाभनामधेयस्य यजमानस्य पापयोगः सर्वकुटुम्बयोगः सर्वेषां पञ्चमहाजनानां क्षेमस्थैर्यधैर्यवीर्यविद्याभयायोग्य ऐश्वर्याणां प्रतिनित्यर्थं धर्मार्थकाममोक्ष चतुर्विधफलपुरुषार्थसिद्ध्यर्थं इष्टकाम्यार्थसिद्ध्यर्थं सर्वाभीष्टफलसिद्ध्यर्थं अरोघ विभगाब्धदा सिद्ध्यर्थं सर्वविद्याप्राप्त्यर्थम् आयुरारोग्यभिवृद्ध्यर्थं ज्ञानवैराग्यता सिद्ध्यर्थं யாருக்கெல்லாம் கல்யாணம் ஆகி சீக்கிரமே விவாக பிராப்தியர்த்தம் சகலகாரிய சித்தியர்த்தம். இல்லை நான் குழந்தைகளுக்கு சொல்றேன், சின்ன குழந்தைகளுக்கு சொல்றேன். दीपलक्ष्मी पूजा, दुर्गालक्ष्मी सरस्वती महादीपलक्ष्मी पूजा, मुक्लोदर पूजां च करिष्य, पूपस् करिष्य, अधुनान्तदेवानां ब्रह्मणात् सर्वे गन्धार्वं देवतां दीपलक्ष्मी नमः ध्यानमावाहयामि। ओम करिष्ये। ओम अस्य श्री ब्रह्मपृष्ठं पञ्चबाणा देवी बाला ओम आं ह्रीं क्रों क्रों ह्रीं हां सं शं सं सं सा अस्यां जीवस्तिस्यां सर्वेन्द्रियाणि वाक् मनस्त्वक् दृष्टन्तु स्वाहा। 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 असनीते वहं जोग पश्यामि अबाधितं स्वामिने सर्वेषां भवेन दीपेऽस्मिन् सन्निधिं कुरु। काश्मीर महानैवेद्यं ஆசனம் சமர்ப்பியாமி. எல்லாருமே இது ஒரு ஒரு பழத்தை நைவேத்தியம் பண்ணிட்டு பழம் அப்புறமா ஒரு ஒரு பழம் வச்சுக்கோங்க நைவேத்தியம் பண்ணிக்கோங்க. இது ஒரு பழம் நைவேத்தியத்துக்கு நைவேத்தியத்துக்கு ஒரு பழம் வச்சுக்கிட்டு நான் அப்படியே பொதுவாக பண்ணிடுறேன். புஷ்பம் இப்போ எல்லாத்தையும் போட்டேன். ஒரு புஷ்பத்தை அந்த பழத்தை சுற்றி அப்படி தீபத்துக்கிட்ட போட்டிருக்கோம். நிவேதியாமி இல்லையா अलङ्करणार्थे पुष्पाणि சரி இங்கே வச்சுக்க இல்லையா இதெல்லாம் கந்தம் வச்சாச்சு. புஷ்பமாலிகாம் சமர்ப்பயாமி புஷ்பைः புஷ்பைः சம்பூஜயாமி. புஷ்பைः சம்பூஜயாமி மாலிகாம். दुर्गालक्ष्मी सरस्वती नमः। ललिता महासुन्दरी नमः। என்ன அர்ச்சனை தான் பண்ண போகிறேன் இல்லையா? அர்ச்சனை தான் இல்லையா? சிந்தூராவரண விக்கிரகாந்தனேன மாணிக்கமொழி ஸ்பிரதே தாராநாயகசேகராம் சுந்தரம் பீமாபீனவக்ஷோருஷாம் अनिमादिभिरावृतामयूगैः ध्यायेद्पद्मासनस्तां विचित्रवसनां पद्मपद्मायताक्षीं हेमापाहैतवस्तां कल्पितसत्येमपद्माम्बराङ्गीं सर्वालङ्कारयुक्तां सततमपेतां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलस्वर्णतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्तासिदेक्षणां सकलशाकपाशां अशेषमोहिनीं मदमाल्यभूषाम्बरां जपाकुसुमदासां अम्बिकां। यथास्थानप्रतिष्ठा शोभनार्थे क्षेमाय। అవసరం లేదు. వాంగ వాంగ వాంగ. ಇಲ್ಲ ಯಾರೋ ಅಂದ. ಇಲ್ಲ ನಿರಂಜನ್. ನಿರಂಜನ ನಿರಂಜನ್ போடா. இந்த இந்த தண்ணியை கொட்டிட்டு வா. Thank you. அவசரம் அப்போ நம்ம பாடலாம்பா. எதுனாலும் பண்ணலாம். நிரஞ்சன் இந்த லைட்டே போடலடா, மறந்து போயிட்டேன். போட்டிருக்கேன். Serial light. ஆஹா, இவ்வளோ கஷ்டப்பட்டுட்டு அதை சொருகி விடணும். அது சொருகி விட்டுட்டா அது ஃபுல்லா. டெக்னீஷியன் வரான். நிரஞ்சன டெக்னீஷியன் ஏதாவது அவமானம் வரான். டெக்னீஷியன் மட்டும் இல்லாம ஆள் இல்லாம. எல்லாம் வந்தான் நிரஞ்சன். இந்த ஹைட்ரோ பவர்லாம் ஒர்க் ஆகுதா நிரஞ்சன்? ஆகுதா? Hydro power. ஆமா, they generate power. Wow. ஆமா, அது வெளியே வரிசையா லைட் எரியுதுல்ல, அது தண்ணியில இருந்து வருது. சூப்பர். இதெல்லாம் யார் ப்ராஜெக்ட்? அவங்க தான், சிவகுமாரும் நிரஞ்சனும். நான் இந்த வேலைக்குள்ள போக மாட்டேன். வெயிட் பண்ணிட்டு இருக்கா, அர்ச்சனை ஆரம்பிச்சிடும். சரியா சரி. இதம் விஷ்ணு விசக்கமே தேசா நிததே பதம் சமூடமஸ்ய பாகம் துரே. எல்லாரும் லஜ்ஜாசனம். ஓம் I'm ஹ்ரீம் ஸ்ரீம் ஓம் ஸ்ரீமாத்ரே நமஹ. விநாயகர் இங்கே வச்சுக்கோங்க. இந்த இந்த பூ பழத்தை எடுத்துருங்க. இந்த வெத்தலை அது எடுத்து வச்சுக்கோ. இங்கே வச்சுக்கோங்க. வெத்தலை இங்கே வச்சுக்கோங்க. வச்சுட்டு அதில் வந்து குங்குமத்தால் பண்ணுங்க. Charger, phone charger. I can hold it there so I can. Om श्रीमात्रे नमः। ओम श्री महाराज्ञे नमः। ओम श्रीमत्सिंहासनेश्वर्यै नमः। ओम चिदग्निकुण्डसम्भूताय नमः। ओम देवकार्यसमुद्यताय नमः। उद्यद्वांसकस्तापाय नमः। ओम चतुर्भागसमन्विताय नमः। राकश्यरूपवाषाढ्याय नमः। ओम क्रोधागाराङ्गसमुज्ज्वलाय नमः। ओम मनोरूपेक्षकोदण्डाय नमः। ओम पञ्चतन्मात्रसायिकाय नमः। निजारुणप्रभापुरमध्यब्रह्माण्डमण्डलाय नमः। ओम शम्पकाशोकपुन्नागसौगन्धिकरसस्थिताय नमः। ओम गोविन्दमणिश्रेणिकनक्कोटीरमण्डिताय नमः। ओम अष्टमीचन्द्रबुद्धादिदलितशोभिताय नमः। ओम मुखचन्द्रकलङ्कापविशेषकाय नमः। वदनस्मरमाङ्गल्यगतोरणसिद्धिकाय नमः। वक्तलक्ष्मीपरीभागचलन्मीनापलोचनाय नमः। नवचम्पकपुष्पादनासादण्डविराजिताय नमः। ओम दारागान्धिरस्कारिनासाभरणवासुराय नमः। कदम्बमञ्जरीकृतकर्णपूरमनोहराय नमः। ताटङ्गैकलीभूततपनोडुपमण्डलाय नमः। पद्मरागसदादर्शपल्पाविकपोलभुवे नमः। नवोत्तमगम्भस्मिनस्काधनित्सदाय नमः। शुद्धविद्यान् पुराकारध्वजपङ्क्तिद्वयोज्ज्वलाय नमः। कर्पूरवीडिकामोदसमावेशजगन्धराय नमः। निजसल्लापमाधुर्यबलिकच्छभ्ये नमः। मन्दस्मितप्रभापुरमज्जत्कामेशमानसाय नमः। अनागलितसादृश्यदिव्यश्रीविराजिताय नमः। कामेशबद्धमाङ्गल्यशुद्धशोभितगन्धराय नमः। ॐ कनकाङ्गदगेयूरकमनीयभुजान्विताय नमः। ॐ रत्नग्रैवे चिन्ताकलोलमुक्ताबलान्विताय नमः। ॐ कामेश्वर प्रेमरत्नमणिपणिवनस्तन्ये नमः। नाभ्यालवालरोमालिलताबलकुशत्वये नमः। लक्षरोमलतादारदासमुन्नये मध्यमाय नमः। स्तनभारलन्मत्तपट्टबन्धवलिप्रियाय नमः। अरुणारुणकौसुम्भवस्त्रभास्करीरत्ये नमः। रत्नकिङ्गिणिकायम्यरसनाताम्भूषिताय नमः। कामेशज्ञातसौभाग्यमहत्वोरुद्वयान्विताय नमः। माणिक्यमुकुटाकारजानुद्वयविराजिताय नमः। इन्द्रकोपपरिक्षिप्तस्मारुणापजङ्गिकाय नमः। गूढकल्पाय नमः। कूर्मपृष्ठज्येष्ठप्रमदान्विताय नमः। नगदितिनमज्जनतमोगुणाय नमः। पदत्रयप्रभाचलपरागतसरोरुगाय नमः। विज्ञानमणिमञ्जीरमन्दिरश्रीपदाम्बुजाय नमः। मराळीमन्तगमनाय नमः। महालावण्यसेवते नमः। सर्वारुणाय नमः। अनवध्याङ्गे नमः। सर्वाभरणभूषिताय नमः। शिवकामेश्वराङ्गस्ताय नमः। शिवाय नमः। स्वाधीनवल्लभाय नमः। सुमेरमध्यसङ्गस्ताय नमः। श्रीमन्नगरनायिकाय नमः। चिन्तामणिनिखान्तस्ताय नमः। पञ्चब्रह्मासनस्थिताय नमः। महापद्माजपीसंस्थाय नमः। कदम्बवनवासिन्ये नमः। सुधासागरमध्यस्थाय नमः। कामाक्ष्यै नमः। कामदायिन्यै नमः। देवर्षिगणसङ्गातस्तूयमानात्मविभवाय नमः। भण्डासुरवधोद्युक्तशक्तिसेनासमन्विताय नमः। सम्पत्करीसमारूढसिन्धूरवचसेविताय नमः। अश्वारूढादिशिताश्वकोटिकोटिभिरावृताय नमः। चक्रराजरथारूढसर्वायुधबहिष्कृताय नमः। जयचक्ररथारूढमञ्जनीबलिसेविताय नमः। जयचक्ररथारूढदण्डनाथपरस्कृताय नमः। ज्वालामालिनिकाक्षिप्तमणिप्राकारमध्यकाय नमः। पण्डसैन्यवधोद्युक्तशक्तिविक्रमहर्षिताय नमः। नित्या पराक्रमाटोपनिरीक्षणसंस्कृताय नमः। पण्डपुत्रवधोद्युक्तबालाविक्रमनन्दिताय नमः। मन्दिन्यम्बारचितविशङ्कवतदोषिताय नमः। विशुक्रप्राणहरणवारागी वीर्यनन्दिताय नमः। कामेश्वरमुखालोककल्पश्रीगणेश्वराय नमः। महागणेशनिर्भिन्नविघ्नेन्द्रप्रहर्षिताय नमः। पण्डासुरेन्द्रनिर्मुक्तसप्तप्रत्यस्य वर्षिण्यै नमः। कलाङ्गलीनभोत्सनारायणाकृत्यै नमः। महापाशुपदास्ताग्निर्दक्तासु सैनिकाय नमः। कामेश्वात्मनित्यक्तसपण्डासु शून्यकाय नमः। ब्रह्मवेन्द्रमहेन्द्राय देवसंस्कृतवैभवाय नमः। अरनेत्राग्निसन्तक्तकामसञ्जीवनौषध्यै नमः। श्रीमते वाग्भवकोटैकस्वरूपमुखपङ्कजाय नमः। कण्ठादकटिपर्यन्तमध्यकूटस्वरूपिण्यै नमः। शक्तिकोटैकदावण्यगट्टितो भागधारिण्यै नमः। मूलमन्त्रात्मिकाय नमः। मूलकुटत्रयकलयपराय नमः। कुलामृतैकरसिकाय नमः। कुलसङ्गीतबालिन्यै नमः। कुलाङ्गनाय नमः। कुलान्तस्थाय नमः। कौलिन्यै नमः। कुलयोगिन्यै नमः। अकुलाय नमः। समयान्तस्थाय नमः। समयाचारतत्पराय नमः। மூலாதார நிலையாய நமः. பிரம்மகிரந்தி விவேதின்யாய நமः. சொல்லுங்க, நீங்க தான் சொல்லுங்க. யார் வச்சிருக்கா? அவளுக்கு என்ன மந்திரம்? ஆமா, மணிப்பூராந்த ரிஜிதாய நமः. நீங்க அது ஸ்லோகம் அது சொல்றாரு, அது வந்து இதுவாக சொல்லணும். மணிப்பூராந்த ரிஜிதாய நமः. விஷ்ணுகிரந்தி விவேதின்யாய நமः. आज्ञाचक्रान्तरालस्थाय आज्ञाचक्रान्तरालस्थाय नमः। रुद्रग्रन्थि नमः। सहस्राराम्बुजारूढाय नमः। सुधासाराभिवर्षिण्यै नमः। तटिलादिसमरुच्ये नमः। षट्चक्रोपरिसंस्थिताय नमः। महाशक्त्यै नमः। कुण्डलिन्यै नमः। विसदन्तधनीयस्यै नमः। भवान्यै नमः। भावनागम्याय नमः। भवारण्यपुरारिकाय नमः। भद्रप्रियाय नमः। भद्रमूर्त्यै नमः। भक्तसौभाग्यदायिन्यै नमः। भक्तिप्रियाय नमः। भक्तिगम्याय नमः। भक्तिवश्याय नमः। भयावहाय नमः। शाम्भव्यै नमः। शारदाराध्याय नमः। सर्वाण्यै नमः। सर्वाधाराय। शर्मदायिन्यै नमः, शाङ्कर्यै शाङ्कर्यै नमः, श्रीकर्यै नमः, साध्यै नमः, शरश्चन्द्रनिवारणाय नमः, साधोदर्यै नमः, शान्तिमध्ये नमः, निराधाराय नमः, निरञ्जनाय नमः, निर्लेपाय नमः, निर्मलाय नमः, नित्याय नमः, निराकाराय नमः, निराकुलाय नमः, निर्गुणाय नमः, निष्कलाय नमः, शान्ताय नमः, निष्कामाय नमः, निर्विप्लवाय नमः, नित्यमुक्ताय नमः, निर्विकाराय नमः, निष्प्रपञ्चाय नमः, निराश्रयाय नमः, नित्यशुद्धाय नमः, नित्यबुद्धाय नमः, निरन्तराय नमः, निरन्तराय नमः, निष्कारणाय नमः, निष्कलङ्काय नमः, निरुपादये नमः, निरीश्वराय नमः, निरोगाय नमः, रागमदन्ये नमः, निर्मदाय नमः, मदनाशिने नमः, निश्चिन्ताय नमः, निरहङ्काराय नमः, निर्मोहाय नमः, मोहनाशिन्ये नमः, निर्ममाय नमः, ममदाहन्त्रे नमः, निष्पापाय नमः, पापनाशिने नमः, निष्क्रोधाय नमः, क्रोधशमन्ये नमः, निर्लोभाय नमः, लोभनाशिने नमः, निःसंशयाय नमः, संशयज्ञे नमः, निर्भयाय नमः, भवनाशिने नमः, निर्विकल्पाय नमः, निराबाधाय नमः, निर्वेदाय नमः, वेदनाशिने नमः, निर्नाशाय नमः, मृत्युमदन्ये नमः, निष्क्रियाय नमः, निष्परिग्रहाय नमः, निस्तुलाय नमः, नीलचुकुराय नमः, निरकायाय नमः, निरत्याय नमः, दुर्लभाय नमः, दुर्गमायाय नमः, दुर्गाय नमः, दुर्गहन्त्रे नमः, सुखप्रदाय नमः, दुष्टदूराय नमः, दुराचारसमन्ये नमः, दोषवर्जिताय नमः, सर्वज्ञाय नमः, सान्त्रकरुणाय नमः, समानाधिकवर्जिताय नमः, सर्वशक्तिमये नमः, सर्वमङ्गलाय नमः, सद्गतिप्रदाय नमः, सर्वेश्वर्यै नमः, सर्वमये नमः, सर्वमन्त्रस्वरूपिणे नमः, सर्वयन्त्रात्मिकाय नमः, सर्वतन्त्ररूपिणे नमः, मनोन्मन्ये नमः, माहेश्वर्यै नमः, महादेव्यै नमः, महालक्ष्म्यै नमः, मृडप्रियाय नमः, महारूपाय नमः, महापूज्याय नमः, महापादकनाशिन्ये नमः, महामायाय नमः, महासत्त्वाय नमः, महाशक्त्यै नमः, महारत्यै नमः, महाभोगाय नमः, महेश्वर्यै नमः, महावीर्याय नमः, महाबलाय नमः, महाबुद्ध्यै नमः, महासिद्ध्यै नमः, महायोगेश्वरेश्वर्यै नमः, महातन्त्राय नमः, महामन्त्राय नमः, महायन्त्राय नमः, महासनाय नमः, महायागक्रमाराध्याय नमः, महाभैरवपूजिताय नमः, महेश्वर महाकल्प महाताण्डव साक्षिणे नमः, महाकामेश महिष्ये नमः, महात्रिपुरसुन्दर्यै नमः, चतुष्षष्टि उपचाराध्याय नमः, चतुष्षष्टि कलामये नमः, महाचतुष्षष्टि कोटि योगिनी गणसेविताय नमः, मनुविद्याय नमः, चन्द्रविद्याय नमः, चन्द्रमण्डलमध्यकाय नमः, चारुरूपाय नमः, चारुहासाय नमः, चारुचन्द्रकलाधराय नमः, चराचर जगन्नाथाय नमः, चक्रराजनिकेतनाय नमः, पार्वत्यै नमः, पद्मनयनाय नमः, पद्मरागसमप्रभाय नमः, पञ्चप्रेतासनासीनाय नमः, पञ्चब्रह्मस्वरूपिण्यै नमः, चिन्मय्यै नमः, परमानन्दाय नमः, विज्ञानगणरूपिण्यै नमः, ध्यानध्यातृध्येयरूपाय नमः, धर्माधर्मविवर्जिताय नमः, विश्वरूपाय नमः, जागरण्ये नमः, स्वपन्त्यै नमः, तैजसात्मिकाय नमः, सूक्ताय नमः, राज्ञात्मिकाय नमः, दुर्याय नमः, सर्वावस्थाविवर्जिताय नमः, सृष्टिगत्ये नमः, ब्रह्मरूपाय नमः, गोप्त्रे नमः, गोविन्दरूपिण्ये नमः, संहारिण्ये नमः, रुद्ररूपाय नमः, तिरोधानकर्ये नमः, ईश्वर्ये नमः, सदाशिवाय नमः, अनुग्रहताय नमः, पञ्चकृत्यपरायणाय नमः, भानुमण्डलमध्यस्थाय नमः, भैरव्ये नमः, भगमालिन्ये नमः, पद्मासनाय नमः, भगवत्यै नमः, पद्मनाभसहोदर्ये नमः, उन्मेषनिमिषोत्पन्नविपन्नभुवनावल्यै नमः, सहस्रशीर्षवदनाय नमः, सहस्राक्षे नमः, सहस्रपदे नमः, आब्रह्मगीतजनन्ये नमः, वर्णाश्रमविधायिन्ये नमः, निजान्यारूपनिगमाय नमः, पुण्यापुण्यफलप्रदाय नमः, हृदि श्रीमन्दसिन्दूरिगतपादाब्जधूलिकाय नमः, सकलागमसन्तोषसुखसम्पुटमौक्तिकाय नमः, पुरुषार्थप्रदाय नमः, पूर्णाय नमः, भोगिन्ये नमः, भुवनेश्वर्यै नमः, अंबिकाय नमः, अनादिनिधनाय नमः, हरिब्रह्मेन्द्रसेविताय नमः, नारायण्ये नमः, नादरूपाय नमः, नामरूपविवर्जिताय नमः, ह्रीङ्कार्यै नमः, ह्रीमत्यै नमः, ह्रीं हृद्याय नमः, हेयोपादेयवर्जिताय नमः, राजराजार्चिताय नमः, राज्ञे नमः, रम्याय नमः राजीवलोचनाय नमः अञ्जन्यै नमः रमण्यै नमः रस्याय नमः रणकिङ्किणीमेखलाय नमः रमाय नमः रागेन्द्रवदनाय नमः रतिरूपाय नमः रतिप्रियाय नमः रक्षाकर्ये नमः राक्षस राक्षसज्ञे नमः रामाय नमः रमणलम्पटाय नमः काम्याय नमः कामकलारूपाय नमः कदम्बकुसुमप्रियाय नमः कल्याण्यै नमः जगदीगन्धाय नमः करुणारससागराय नमः कलामध्ये नमः कलानाथाय नमः कान्ताय नमः कादम्बरीप्रियाय नमः वरदाय नमः वामनयनाय नमः वाणीमदविह्वलाय नमः विश्वादिकाय नमः वेदवेद्याय नमः विन्द्याचलनिवासिन्ये नमः विधात्र्यै नमः वेदजन्ये नमः विष्णुमायाय नमः विलासिन्ये नमः क्षेत्रस्वरूपाय नमः क्षेत्रेश्यै नमः क्षेत्रक्षेत्रज्ञपालिन्यै नमः शैवविद्यविनिर्मुक्ताय नमः क्षेत्रबाधसमर्चिताय नमः विजयाय नमः विघ्नाय नमः वन्द्याय नमः वन्दारजनवत्सलाय नमः वाक्वादिन्यै नमः वामकेश्यै नमः वन्यमण्डलवासिन्यै नमः भक्तिमत्कल्पलतिकाय नमः पशुपाशविमोषिण्यै नमः समदाशेषपाषण्डाय नमः सदाचारप्रवर्तिकाय नमः तापत्र्याप्तिसन्तप्तसमाह्लादनचन्द्रिकाय नमः तरुण्यै नमः तापसाराध्याय नमः तन्मध्याय नमः तमोपहाय नमः चित्त्यै नमः तत्परलक्षार्थाय नमः हृदयरसरूपिण्यै नमः स्वात्मानन्दलवीभूतब्रह्माद्यानन्दसन्तत्यै नमः पराय नमः प्रत्यक्षितीरूपाय नमः पश्यन्त्यै नमः परदेवताय नमः मध्यमाय नमः वैखरीरूपाय नमः वर्तमानसंसिकाय नमः कामेश्वरप्राणनाट्यै नमः कृतज्ञाय नमः कामपूजिताय नमः शृङ्गारसम्पूर्णाय नमः जयाय नमः जालन्धरस्थिताय नमः ओद्यानप्रियनिलयाय नमः बिन्दुमण्डलवासिन्यै नमः रघोयागक्रमाराध्याय नमः जगत्तर्पणकल्पिताय नमः सत्यप्रसादिन्यै नमः विश्वसाक्षिण्यै नमः साक्षिरज्जिताय नमः षडङ्गदेवतायुक्ताय नमः षाड्गुण्यपरिपूरिताय नमः नित्यक्लिन्नाय नमः निरुपमाय नमः निर्वाणसुखदायिन्यै नमः नित्याषोडशिकारूपाय नमः श्रीकण्ठार्थशरीरिण्यै नमः प्रभावद्यै नमः प्रभारूपाय नमः प्रसिद्धाय नमः परमेश्वर्यै नमः मूलप्रकृत्यै नमः अव्यक्ताय नमः व्यक्ताव्यक्तस्वरूपिण्यै नमः व्यापिन्यै नमः विविधाकाराय नमः विद्याविद्यास्वरूपिण्यै नमः महाकामेशनयनकुमुदाग्लारगोमद्यै नमः भक्तहात्तरमयवेदभानुमद्भानुसङ्गत्यै नमः शिवदुर्गे नमः शिवाराध्याय नमः शिवमूर्त्यै नमः शिवन्तर्यै नमः शिवप्रियाय नमः शिवपराय नमः शिष्टेष्टाय नमः शुद्धपूजिताय नमः अप्रमेयाय नमः स्वप्रकाशाय नमः मनोवाचा महोचराय नमः चिच्चक्त्यै नमः चेतनारूपाय नमः जगशक्त्यै नमः जगात्मिकाय नमः गायत्र्यै नमः जागृत्यै नमः सन्ध्याय नमः ध्वजवृन्दनिषेविताय नमः तत्त्वासनाय नमः तस्मै नमः तुभ्यं नमः पञ्चकोशान्तरस्थिताय नमः निःसीममहिम्ने नमः नित्ययौवनाय नमः मदशालिन्यै नमः मदपूर्णरक्ताक्षे रक्ताक्षे नमः मत्पादकटभुवे नमः चन्दनप्रवलिक्ताङ्गे नमः काम्बे विष्णुप्रियाय नमः कुशलाय नमः कोमलाकाराय नमः गुरुकुल्लाय नमः कुलेश्वर्यै नमः कुलकुण्डालयाय नमः तत्परसेविताय नमः कुमारगणनाथाम्बाय नमः तुष्ट्ये नमः पुष्ट्ये नमः मध्ये नमः धृत्ये नमः शान्त्यै नमः स्वस्तिमध्ये नमः कान्ते नमः नन्दिन्ये नमः विघ्ननाशिन्ये नमः तेजोवते नमः त्रिनयनाय नमः लोलाक्षीकामरूपिण्यै नमः मालिन्यै नमः अन्तिन्यै नमः मात्रे नमः मलयाचलवासिन्ये नमः सुमुखे नमः रणिन्ये नमः सुब्रवे नमः शोभनाय नमः सुरनायिकाय नमः कालकण्ठ्ये नमः कान्तिमत्यै नमः रूपिण्यै नमः सूक्ष्मरूपिण्यै नमः वज्रेश्वर्यै नमः वामदेव्यै नमः वयोवत्साविवर्जिताय नमः सिद्धेश्वर्यै नमः सिद्धविद्याय नमः सिद्धमात्रे नमः यशस्विन्यै नमः विशुद्धिचक्रनिलयाय नमः आरक्तवर्णाय नमः त्रिलोचनाय नमः खट्वाङ्गादिप्रहरणाय नमः वदनैकसमन्विताय नमः पायसान्नप्रियात्रस्ताय नमः पशुलोकभयङ्कर्यै नमः अमदादिमहाशक्तिसमृताय नमः दाकिनीश्वर्यै नमः अनाहताब्जनिलयाय नमः श्यामाभाय नमः वदनद्वयाय नमः तंश्रोज्ज्वलाय नमः अक्षमालादिधराय नमः रुधिरसंस्थिताय नमः कालरात्र्यादिशक्त्योग्रवधाय नमः स्निग्धोदनप्रियाय नमः महावीरेन्द्रवरदाय नमः राकिण्यम्बारूपिण्यै नमः मणिपूराब्जनिलयाय नमः वदनत्रयसंयुताय नमः वज्राधिकारिभोगेदाय नमः। धामर्यादिभिरावृताय नमः, रक्तवर्णाय नमः, मांसनिष्ठाय नमः, पुटाण्डप्रीतमानसाय नमः, समस्तभक्तसुखदाय नमः, लाकिन्यम्बास्वरूपिण्यै नमः, स्वाहाय नमः, जगताय नमः, चतुर्भक्तमनोहराय नमः, स्थूलाध्यायसम्पन्नाय नमः, बीतवर्णाय नमः, अधिगर्विताय नमः, मेधोनिष्ठाय नमः, मधुप्रीताय नमः, वन्दिन्यादिसमन्विताय नमः, तर्जन्यासक्तहृदयाय नमः, रागिणीरूपधारिण्यै नमः, भुजारूढाय नमः, पञ्चवक्ताय नमः, अस्थिसंस्थिताय नमः, अङ्कुशादिप्रकरणाय नमः, वरदादिनिषेविताय नमः, उद्घोषणासक्तसिद्धाय नमः, वाकिन्यम्बास्वरूपिण्यै नमः, आज्ञाचक्राब्जनिलयाय नमः, शुक्लवर्णाय नमः, षडाननाय नमः, मज्जासंस्थाय नमः, हंसवती मुख्यशक्तिसमन्विताय नमः, हरिद्रान्यैकरसिकाय नमः, आग्नेयरूपधारिण्यै नमः, सहस्रलोकपद्मस्थाय नमः, सर्ववर्णोपशोभिताय नमः, सर्वायुधधराय नमः, शुक्लसंस्थिताय नमः, सर्वतोमुख्यै नमः, सर्वोदनप्रीतिचित्ताय नमः, याकिन्यम्बास्वरूपिण्यै नमः, स्वाहाय नमः, स्वधाय नमः, अमर्त्याय नमः, मेधाय नमः, श्रुत्यै नमः, स्मृत्यै नमः, अनुत्तमाय नमः, पुण्यकीर्त्यै नमः, पुण्यलभ्याय नमः, पुण्यश्रवणकीर्तनाय नमः, पुलोमजार्चिताय नमः, बन्धमोषिण्यै नमः, बर्बरालकाय नमः, विमर्शरूपिण्यै नमः, विद्याय नमः, वेदादिजगत्प्रसुवे नमः, सर्वव्याधिप्रशमन्यै नमः, सर्वमृत्युनिवारण्यै नमः, अग्रगण्याय नमः, अचिन्त्यरूपाय नमः, कलिकल्मषनाशिन्यै नमः, कात्यायन्यै नमः, कालहन्त्यै नमः, कमलाक्षनिषेविताय नमः, ताम्बूलपूरितमुख्यै नमः, राजनीकुसुमप्रभाय नमः, विहाक्ष्यै नमः, मोहिन्यै नमः, मुख्याय नमः, मृडान्यै नमः, पितृरूपिण्यै नमः, नित्यतृप्ताय नमः, भक्तनिधये नमः, नियन्त्रे नमः, निखिलेश्वर्यै नमः, मैत्रादिवासनालिप्याय नमः, महाप्रलयसाक्षिण्यै नमः, परस्परशक्त्यै नमः, प्रज्ञानगणरूपिण्यै नमः, मातृबाणादस मत्ताय नमः, मातृकावर्णरूपिण्यै नमः, महाकैलासनिलयाय नमः, मृणालमधुकोल्लताय नमः, महनीयाय नमः, दयामूर्त्यै नमः, महासाम्राज्यशालिन्यै नमः, आत्मविद्याय नमः, महाविद्याय नमः, श्रीविद्याय नमः, कामसेविताय नमः, श्रीषोडशाक्षरीविद्याय नमः, त्रिकूटाय नमः, कामकोटिकाय नमः, कटाक्षकिङ्गिरीभूतकमलाकोटिसेविताय नमः, शिरस्थिताय नमः, चन्द्रनिभाय नमः, बालस्थाय नमः, इन्द्रधनुप्रभाय नमः, हृदयस्थाय नमः, त्रिकोणान्ध्रदीपिकाय नमः, दाक्षायण्यै नमः, दैत्यहन्त्यै नमः, दक्षयज्ञविनाशिन्यै नमः, धरान्दोलितरीकाक्ष्यै नमः, दरहासोज्ज्वलन्मुख्यै नमः, गुरुमूर्त्यै नमः, गुणनिधये नमः, गोमात्रे नमः, गोजन्मभवे नमः, देवेश्यै नमः, दण्डनीतिस्थाय नमः, तगराकाशरूपिण्यै नमः, प्रतिपन्मुख्यराकान्तदिमण्डलपूजिताय नमः, कलात्मिकाय नमः, कलानाथाय नमः, काव्यालापविमोदिन्यै नमः, शशामरमावनि सभ्यलक्षणसेविताय नमः, आदिशक्त्यै नमः, अमेयाय नमः, आत्मने नमः, परमाय नमः, वामनागते नमः, अनेककोटिब्रह्माण्डजनन्ये नमः, दिव्यविग्रहाय नमः, किङ्कार्ये नमः, देवलाय नमः, गुह्याय नमः, कैवल्यपददायिन्ये नमः, त्रिपुराय नमः, त्रिजगद्वन्द्याय नमः, त्रिमूर्तये नमः, त्रिदशेश्वर्ये नमः, त्र्यक्षर्ये नमः, दिव्यगन्धाढ्याय नमः, सिन्दूरतिलकाञ्चिताय नमः, उमाशैलेन्द्रधनयाय नमः, भव्ये नमः, गन्धर्वसेविताय नमः, विश्वगर्भाय नमः, स्वर्णगर्भाय नमः, अवरदाय नमः, वागदीश्वर्यै नमः, ज्ञानगम्याय नमः, अपरिच्छेद्याय नमः, ज्ञानदाय नमः, ज्ञानविग्रहाय नमः, सर्ववेदान्तसंवेद्याय नमः, सत्यानन्दस्वरूपिण्यै नमः, लोपामुद्राचिताय नमः, लीलाय नमः, युद्धब्रह्माण्डमण्डलाय नमः, अदृश्याय नमः, दृश्यरहिताय नमः, विज्ञाते नमः, वेद्यवर्जिताय नमः, योगिन्ये नमः, योगताय नमः, योग्याय नमः, योगानन्दाय नमः, युगन्धराय नमः, इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणे नमः, सर्वाधाराय नमः, सुप्रतिष्ठाय नमः, सदसद्रूपधारिण्ये नमः, अष्टमूर्त्ये नमः, अजजैत्रे नमः, लोकयात्र विधायिन्ये नमः, एकाकिन्ये नमः, भूमरूपाय नमः, निर्द्वैताय नमः, द्वैतवज्जिताय नमः, अन्नदाय नमः, वसुधाय नमः, वृद्धाय नमः, ब्रह्मात्मैकस्वरूपिण्ये नमः, लोकते नमः, ब्राह्मण्ये नमः, ब्राह्म्ये नमः, ब्रह्मानन्दाय नमः, बलिप्रियाय नमः, पाशारूपाय नमः, जगत्सेनाय नमः, भावाभावविवर्जिताय नमः, सुखाराध्याय नमः, सुभगर्ये नमः, शोभनाय सुलभागत्यै नमः, राजराजेश्वर्यै नमः, राज्यदायिन्ये नमः, राज्यवल्लभाय नमः, राजकृपाय नमः, राजपीठ निवेशित निजाश्रिताय नमः राज्यलक्ष्मी नमः भोजनादाय नमः चतुरंग बलेश्वर्यै नमः साम्राज्यदायिन्यै नमः सत्यसन्धाय नमः सागरमेखलाय नमः दीक्षिताय नमः दैत्यसमन्वये नमः सर्वलोकवशङ्कर्यै नमः सर्वार्थदात्रे नमः सावित्र्यै नमः सच्चिदानन्दस्वरूपिण्यै नमः देशकालापरिच्छिन्नाय नमः सर्वदाय नमः सर्वमोगिन्यै नमः सरस्वत्यै नमः शास्त्रमय्यै नमः गुहाम्बाय नमः गुह्यरूपिण्यै नमः सर्वोपाधिविनिर्मुक्ताय नमः सदाशिवपतिव्रताय नमः सम्प्रदायेश्वर्यै नमः साधने नमः जय नमः गुरुमण्डलरूपिण्यै नमः प्रोतीर्णाय नमः महाराज्याय नमः मायाय नमः मधुमध्ये नमः मह्यै नमः गणाम्बाय नमः गुह्यकाराध्याय नमः कोमलाङ्ग्यै नमः गुरुप्रियाय नमः स्वतन्त्राय नमः सर्वतन्त्रेश्यै नमः दक्षिणामूर्तिरूपिण्यै नमः सनकादिसमाराध्याय नमः शिवज्ञातप्रदाय नमः चित्कलाय नमः आनन्दकलिकाय नमः प्रेमरूपाय नमः प्रियङ्कर्यै नमः नारायणप्रीताय नमः पञ्चविद्याय नमः नटेश्वर्यै नमः नित्याजगदधिष्ठानाय नमः मुक्तिदाय नमः मुक्तिरूपिण्यै नमः दास्यप्रियाय नमः लयकर्यै नमः लज्जाय नमः रम्भादिवन्दिताय वन्दिताय नमः भवदावसुधाविष्यै नमः पापारण्यदवानलाय नमः दौर्भाग्यदूलवादूलाय नमः जराध्वान्तरविप्रभाय नमः वाक्याब्धिसन्धिकाय नमः भक्तचित्तकेकिकनागनाय नमः रोगपर्वतसम्बोधये नमः विद्युदारकुठारिकाय नमः महेश्वर्यै नमः महाकाल्यै नमः महाग्रासाय नमः महासनाय नमः अपर्णाय नमः चण्डिकाय नमः चण्डमुण्डासुरनिषूदिन्यै नमः सदाशरात्मिकाय नमः सर्वलोकेश्यै नमः विश्वदारिण्यै नमः त्रिवर्गदात्र्यै नमः सुभगाय नमः त्र्यम्बकाय नमः त्रिगुणात्मिकाय नमः स्वर्गाभवर्गदाय नमः जपा- शुभाय नमः पुष्पनिभागते नमः ओजोध्ये नमः युधिधराय नमः यज्ञरूपाय नमः योगिनाय नमः दुराराध्याय नमः दुरादर्शाय नमः पाटलीकुसुमप्रियाय नमः महत्त्वे नमः मेरुनिलयाय नमः मन्दारकुसुमप्रियाय नमः वीराराध्याय नमः विराट्रूपाय नमः रजसे नमः विशुदोमुख्ये नमः प्रत्यग्रूपाय नमः पराकाशाय नमः प्राणदाय नमः प्राणरूपिण्ये नमः मार्ताण्डभैरवाराध्याय नमः मन्दिनीनिष्कराजतुले नमः त्रिपुरेश्यै नमः जयत्सेनाय नमः निश्चयपुण्याय नमः परापराय नमः सत्यज्ञानानन्दरूपाय नमः सामरस्यपरायणाय नमः कपर्दिन्ये नमः कलामालाय नमः कामदुगे नमः कामरूपिण्ये नमः कलानिधिये नमः काव्यकलाय नमः रसज्ञाय नमः रससेवके नमः पुष्टाय नमः पुरातनाय नमः पूज्याय नमः पुष्करेक्षणाय नमः परस्मै ज्योतिषे नमः परस्मै धाम्ने नमः परमानवे नमः परात्पराय नमः पाशहस्ताय नमः पाशान्त्रे नमः परमन्त्रविभेदिन्ये नमः मूर्ताय नमः अमूर्ताय नमः अनित्यदुत्ताय नमः मुनिमानसकंसिकाय नमः सत्यव्रताय नमः सत्यरूपाय नमः सर्वान्तर्यामिन्ये नमः सत्ये नमः ब्राह्मण्ये नमः ब्रह्मण्ये नमः जनन्ये नमः बहुरूपाय नमः उदार्चिताय नमः प्रसवित्रे नमः प्रचण्डाय नमः आज्ञाय नमः प्रतिष्ठिताय नमः प्रकटाकृते नमः प्राणेश्वर्ये नमः प्राणदात्रे नमः पञ्चाशत्पीठरूपिण्ये नमः विशृङ्गलाय नमः विविक्तस्थाय नमः वीरमात्रे नमः वीरप्रसुवे नमः मुकुन्दाय नमः मुक्तिनिलयाय नमः मूलविग्रहरूपिण्ये नमः भावज्ञाय नमः भवलोकज्ञे नमः भवचक्रप्रवर्तिन्ये नमः छन्दसाराय नमः शास्त्रसाराय नमः मन्त्रसाराय नमः पदोदर्ये नमः उदारकीर्तये नमः उद्धामवैभवाय नमः वर्णरूपिण्ये नमः जन्ममृत्युजरादत्तजनविश्रान्तिदायिन्ये नमः सर्वोपनिषदुद्युक्ताय नमः शान्तितीर्थकलात्मिकाय नमः गम्भीराय नमः गगनान्तस्थाय नमः गर्विताय नमः गानलोलुपाय नमः कल्पनारहिताय नमः काष्ठाय नमः कान्तार्थविग्रहाय नमः कार्यकारणनिर्मुक्ताय नमः कामकेलितरङ्गिताय नमः कनकनकतारङ्गाय नमः लीलाविग्रहधारिण्ये नमः अजाय नमः शैवनिर्मुक्ताय नमः मुक्ताय नमः क्षिप्रप्रसादिन्ये नमः अन्तर्मुखसमाराध्याय नमः बहिर्मुखचतुर्लभाय नमः त्रय्यै नमः त्रिवर्गनिलयाय नमः कृष्णाय नमः विप्रमालिन्ये नमः निरामयाय नमः निरालम्बाय नमः स्वात्मारामाय नमः सुधाशितये नमः भङ्गनिर्भङ्गसमुद्रणमण्डिताय नमः यज्ञप्रियाय नमः यज्ञरूपाय नमः यजमानस्वरूपिण्ये स्वरूपिण्ये नमः धर्माधाराय नमः धनाध्यक्षाय नमः धनधान्यविवर्धिन्ये नमः। विप्रप्रियाय नमः, विश्वरूपाय नमः, विश्वभ्रमणकारिण्ये नमः, विश्वव्यासाय नमः, विष्णुरूपाय नमः, वैष्णव्ये नमः, विष्णुरूपिण्ये नमः, अयोन्यै नमः, योनिनिलयाय नमः, कूटस्थाय नमः, कुलरूपिण्ये नमः, वीरगोष्ठीप्रियाय नमः, वीराय नमः, नैष्कर्म्याय नमः, नादरूपिण्ये नमः, विज्ञानकरणाय नमः, कल्याय नमः, विदक्ताय नमः, वैन्दवासनाय नमः, तत्त्वादियाय नमः, तत्त्वमय्यै नमः, तत्त्वमर्थस्वरूपिण्ये नमः, कामगानप्रियाय नमः, सौम्याय नमः, सदाशिवकुटुम्बिन्ये नमः, सव्यापसव्यमार्गस्थाय नमः, सर्वापत्तिनिवारिण्ये नमः, स्वस्थाय नमः, स्वभावमधुराय नमः, धीराय नमः, धीरसमर्चिताय नमः, चैतन्याख्यसमाराध्याय नमः, चैतन्यकुसुमप्रियाय नमः, सदोदिताय नमः, सदादुष्टाय नमः, करुणादित्यपालकाय नमः, दक्षिणा दक्षिणाराध्याय नमः, रस्मेर्मुखाम्बुजाय नमः, कौलिनी केवलाय अनर्घकैवल्य स्तोत्रप्रियाय नमः, श्रुतिमध्ये नमः, श्रुतिसंस्कृतवैभवाय नमः, वनस्पत्यै नमः, मानवद्यै नमः, महेश्यै नमः, मङ्गलागते नमः, विश्वमात्रे नमः, जगद्धात्र्यै नमः, विशालाक्ष्यै नमः, विरागिण्ये नमः, प्रगल्पाय नमः, परमोदाराय नमः, परामोदाय नमः, मनोन्मन्ये नमः, महेश्यै नमः, विमानस्थाय नमः, वज्रिण्यै नमः, वामकेश्वर्यै नमः, पञ्चयज्ञप्रियाय नमः, पञ्चप्रेतमञ्जादिशायिन्यै नमः, पञ्चम्यै नमः, पञ्चभूतेश्यै नमः, पञ्चशङ्ख्योपशारिण्यै नमः, शाश्वत्यै नमः, शाश्वतैश्वर्याय नमः, शर्मदाय नमः, शम्भुमोहिन्ये नमः, धराय नमः, धरसुताय नमः, धर्मिण्यै नमः, धर्मवर्धिन्यै नमः, लोकावर्धिन्ये नमः, लोकातीताय नमः, गुणातीताय नमः, सर्वातीताय नमः, समात्मिकाय नमः, बन्धुसुप्रियाय नमः, बालाय नमः, लीलाविनोदिन्यै नमः, सुमङ्गल्ये नमः, सुखकर्ये नमः, सुवेशाख्याय नमः, सुवासिन्यै नमः, सुवासिन्यर्चनप्रीताय नमः, आशोभनाय नमः, शुद्धमानसाय नमः, बिन्दुदर्पणसन्तुष्टाय नमः, पूर्वजाय नमः, त्रिपुराम्बिकाय नमः, रसमुद्धा समाराध्याय नमः, त्रिपुराश्रीवशङ्कर्यै नमः, ज्ञानमुद्धाय नमः, ज्ञानगम्याय नमः, ज्ञानज्ञेयस्वरूपिण्यै नमः, योनिमुद्धाय नमः, त्रिकण्डेश्यै नमः, त्रिगुणाय नमः, अम्बाय नमः, त्रिकोणकाय नमः, अनकाय नमः, अद्भुतचारित्र्ये नमः, वाञ्छितार्थप्रदायिन्यै नमः, अभ्यासातिशयज्ञाताय नमः, षडत्वातीतरूपिण्यै नमः, अव्याजकरुणामूर्तये नमः, अज्ञानध्वान्तदीपिकाय नमः, आपालकोपविदिताय नमः, सर्वानुल्लङ्घ्य शासनाय नमः, श्रीचक्रराजनिलयाय नमः, श्रीमत्त्रिपुरसुन्दर्यै नमः, श्रीशिवाय नमः, शिवशैक्यैकरूपिण्यै नमः, ललिताम्बिकायै नमः। ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मभद्राय दाक्षीं हेमाभां पीतवस्त्रां करकलितलसत् हेमपद्माम्बराङ्गीं सर्वालङ्कारयुक्तां सद्गुणभेदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुगुणतां सकलसम्पत्प्रदात्रीं सकुङ्कुमविलेपनामणिकचुम्बिकस्तूरिकां समन्तहसितेक्षणां सुसरजापभाषाङ्कुशामशेषजनमोहिनीं मरणमाल्यभूषां वरां जपाकुसुमभासुरां जपवितौ स्मरेदम्बिकाम्। பழத்தை நிவேத்தியம் பண்ணிக்கோங்க. எல்லாருமே பழம் வைக்கல, இந்த குழந்தை பழம் வச்சிருந்தேன். வாழைப்பழம் பழம் எல்லாரும் டிஸ்ட்ரிபியூட் பண்ணிடுவோம். அவளுக்கு பழம் அடிச்சிருந்து அவர் உடைப்பாரா? முடியுமா? இல்லைன்னா வேண்டாம், இருக்கட்டும், பழம் இருக்கட்டும். It's okay. வேண்டாம். சரி, கடைசியில் இருக்கு மகாநிலை. அமிர்தம் பவது, அமிர்தம். அமிர்தம் மகாநிலை. சக்கரை பொங்கல். அங்கே இங்கே ஆசனம் இருக்கா மாற்றி. இதுக்கப்புறம் நைவேத்தியம் இருக்கா? என்ன நைவேத்தியம்? ஆமா, நைவேத்தியம் இருக்கு, சக்கரை பொங்கல் இருக்கு, எல்லாம் இருக்கு. நம்ம சாஸ்திரநாமத்தை ஆமா, இப்ப பண்ணிடுவோம். சுப்பிரமணிய அஷ்டமி. அது அப்புறம் பண்றேடோ, அப்புறம் பண்ணிக்கிறேடோ. ஆமா, பெரிய அஷ்டமி. இப்போ பண்ண பெரிய அஷ்டம் ஸ்தோத்திரம். பெரிய அஷ்டோத்திரம், சுப்பிரமணிய அஷ்டோத்திரம். இப்போவா? அது சொல்லலையே எனக்கு. ஆமா. எனக்கு தெரியாது. இல்ல, அது சாஸ்திரநாமத்துக்கு நீங்க ஓ, சரி சரி, அப்போ பண்ணிடுவோம். முடிச்சுட்டு அப்புறம் பண்ணிடலாம். நீங்கள் பண்ணிடுங்க. ஆ? தாராளமா. அப்போ மற்ற நைவேத்தியம் அப்போ பெரியவா அர்ச்சனை சொல்லுங்க. சொல்லிடுவா அப்போ? ஆமா. ஆமிதம் விஷ்ணு விசக்கிரமே தேதா நிததே பதம் சமூடமஸ்ய பாகம். சரி, குங்குமத்திலே பண்ணிடலாம். பெரியவளுக்கும் காமாட்சி தானே, சொல்லிக்கலாம். ஓம் காஞ்சி காமகோடி பீடாதீஸ்வராய நம, ஸ்ரீ சந்திரசேகரேந்திர சரஸ்வதி சத்குருभ्यो நம, கன்யாஜாசிரம சிகராய நம, காஷாயனந்ததாரிணே நம, சர்வபீடாவஹாரிணே நம, சுவாமிநாதகுரவே நம, கருணாசாகராய நம, ஜெகதாகிருஷ்ண சக்திமதே நம, சர்வச்சராச்சர தேஸ்தாய நம, பக்தபரிபாலக சிரேஷ்டாய நம, தர்மபரிபாலகாய நம, ஸ்ரீ ஜெயேந்திர சரஸ்வதி ஆச்சாரியாய நம, ஸ்ரீ விஜயேந்திர சரஸ்வதி பூஜிதாய நம, ராய நம, பக்தஜனப்பிரியாய நம, பிரம்மவிஷ்ணுசிவைக்கஸ்வரூபாய நம, காஞ்சிக்ஷேத்திரவாசாய நம, கைலாசகரவாசாய நம, ஸ்வதர்ம பரிபோஷகாய நம, சாதுர்வணி ரட்சகாய நம, லோகரக்ஷ சங்கல்பாய நம, பிரம்மனிஷ்டாபராய நம, சர்வபாபகராய நம, பிரம்மரக்ஷ சந்துஷ்டாய நம, பக்தாபித ஜனஸ்வீகர்த்தே நம, சர்வோபனிஷத் சாரஜ்ஞாய நம, சர்வதார்த்தகம்யாய நம, சர்வலோகபிதாமகாய நம, ब्रह्मण्यपोषकाय नमः, नानाविधपुष्पार्चितपदाय नमः, रुद्राक्षकिरीटधारिणे नमः, भस्मोद्वेदविग्रहाय नमः, सर्वज्ञाय नमः, सर्वचराचरव्यापकाय नमः, अनेककृष्णपरिपालकाय नमः, अनस्साञ्चल्यनिवर्तकाय नमः, अभयगस्ताय नमः, भयापहाय नमः, यज्ञपुरुषाय नमः, यज्ञानुष्ठानचित्तदाय नमः, यज्ञसम्पन्नाय नमः, यज्ञसहायकाय नमः, यज्ञबलताय नमः, यज्ञप्रियाय नमः, उपमानरहिताय नमः, बलिहरुद्राक्षकाधारिणे नमः, चातुर्वण्यसमदृष्टे नमः, दिग्गजसाम अथर्वण चतुर्वेद संरक्षकाय नमः, दक्षिणामूर्तिस्वरूपाय नमः, जाग्रत्स्वप्नअवस्थातीताय नमः, कोटिसूर्यतुल्यतेजोमय शरीराय नमः, साधुसङ्घसंरक्षकाय नमः, पूजा निर्वर्तकाय नमः, गुरुपादिका पूजा रन्ध्राय नमः, गङ्गाभिषिक्ताय नमः, स्वर्णबिल्वदलपूजिताय नमः, सर्वजीवमोक्षदाय नमः, मोहवाग्रहनिपुणाय नमः, नेत्रदीक्षादानाय नमः, द्वादशलिङ्गस्थापकाय नमः, ज्ञानरसज्ञाय नमः, ब्रह्मज्ञानोपदेशकाय नमः, सकलकलासिद्धिदाय नमः, चातुर्वर्ण्यपूजिताय नमः, अनेकभाषासम्भाषणकोविदाय नमः, अष्टसिद्धिप्रदायकाय नमः, श्रीशारदामणसुप्रीताय नमः, नित्य अन्नदानसुप्रीताय नमः, ओम प्रार्थनामात्रसुलभाय नमः, ओम प्रार्थनामात्रसुलभाय नमः, ओम प्रार्थनामात्रसुलभाय नमः, पादयात्राप्रियाय नमः, नानाविधमतपण्डिताय नमः, श्रुतिस्मृतिपुराणज्ञाय नमः, देवयक्ष किन्नरकिम्पुरुषपूज्याय नमः, श्रवणानन्दकरकीर्तये नमः, सच्चिदानन्दाय नमः, अद्वैतानन्दपरिताय नमः, अव्याजकरुणामूर्तये नमः, सर्ववैष्णवादिमान्याय नमः, शङ्कराचार्याय नमः, चन्द्रकमण्डलकर्ताय नमः, वीणामृदङ्गाय सकलवाद्यनाथस्वरूपाय नमः, रामकथारसिकाय नमः, वेदवेदाङ्ग अहमाय सकलकलासप्रवर्तकाय नमः, हृदय गुगाचाय नमः, तदरुद्रीयवर्णितस्वरूपाय नमः, केदारेश्वरनाथाय नमः, अविद्यानाशकाय नमः, निष्कामकर्म उपदेशकाय नमः, लघुभक्तिमार्गोपदेशकाय नमः, लिङ्गस्वरूपाय नमः, शालग्रामसूक्ष्मस्वरूपाय नमः, कालाट्यां शङ्करकीर्तिस्तम्भनिर्माणकर्त्रे नमः, जितेन्द्रियाय नमः, शरणागतत्सलाय नमः, श्रीशैलशिखरवासाय नमः, जम्बुकनाथविनोदाय नमः, वृषभारूढाय नमः, दुर्मदनाशकाय नमः, आविचारिकदोषकर्त्रे नमः, मिताहाराय नमः, मृत्युमोक्षाशक्ताय नमः, श्रीचक्रादिदत्ताय नमः, दास अनुग्रहकृते नमः, अनुराधानक्षत्रजाताय नमः, सर्वलोकज्ञातशीलाय नमः, श्री वेंकटेश्वर शरणपद्मष्टपदाय नमः, श्री त्रिपुरसुन्दरी समेत कंदमौलीश्वर पूजा प्रियाय नमः, नानाविधपरिमळपत्रपुष्पाणि समर्पयामि। ॐ सुब्रह्मण्यम। விளக்குலேயே பண்ணலாம், குங்குமம் இதில் பண்ணலாம், பூவால் பண்ணலாம். பூவால் Yes sir. என்ன சார் சொல்றீங்க? ஸ்மைல் பண்ண சொல்றாங்க. ஓஹோ. ம். இருக்குதா? ॐ स्कन्धाय नमः, ॐ गुहाय नमः, षण्मुखाय नमः, बालनेत्रसुताय नमः, प्रभवे नमः, पिङ्गळाय नमः, कृत्तिकासुनवे नमः, ॐ शिखिवाहनाय नमः, द्विषद्भुजाय नमः, द्विषन्नेत्राय नमः, शक्तिधराय नमः, पिसीदाश प्रपञ्चनाय नमः, दारकासुरसंहारिणे नमः, रक्षोदविमर्दनाय नमः, मत्ताय नमः, प्रमत्ताय नमः, उन्मत्ताय नमः, सुरसैन्यसुरक्षकाय नमः, देवसेनापतये नमः, विज्ञाय नमः, कृपालवे नमः, भक्तवत्सलाय नमः, वासनवे नमः, शक्तिधराय नमः, ॐ कुमाराय नमः, क्रौञ्चधारणाय नमः, सेनान्ये नमः, ॐ क्रौञ्चधारण सेनान्य अग्निजन्मने नमः, विशाखाय नमः, शङ्करात्मजाय नमः, शिवस्वामिने नमः, गणस्वामिने नमः, सर्वस्वामिने नमः, सनातनाय नमः, अनन्तशक्तये नमः, अक्षोभ्याय नमः, अक्षोभ्याय नमः, अक्षोभ्य पार्वतीप्रिय नन्दनाय नमः, गङ्गासुताय नमः, शरद्भूताय नमः, अवुधाय नमः, अवघात्मजाय नमः, जृम्भाय नमः, प्रजृम्भाय नमः, उज्जृम्भाय नमः, कमलासनसंस्थिताय नमः, एकवर्णाय नमः, द्विवर्णाय नमः, त्रिवर्णाय नमः, सुमनोहराय नमः, चतुर्वर्णाय नमः, पञ्चवर्णाय नमः, प्रजापतये नमः, ॐ प्रजापतये नमः, बृहस्पतये नमः, अग्निगर्भाय नमः, शमीगर्भाय नमः, विश्वदेजसे नमः, सुरारिघ्ने नमः, सदाय नमः, शुभकराय नमः, वासुभाय नमः, वडुवेषप्रदे नमः, भूषणे नमः, कवस्ते नमः, चन्द्रवर्णाय नमः, कलाधराय नमः, मायाधराय नमः, मायिने नमः, कैवल्यसुगताय नमः, कैवल्याय नमः, शङ्करात्मजाय विश्वयोने नमः, यमयात्मने नमः, तेजोनिते नमः, अनामयाय नमः, परमेष्ठ्याय परब्रह्मणे नमः, परब्रह्मणे वेदगर्भाय नमः, विराट्सुताय नमः, पुलिन्दकन्यावत्ये नमः, महासरस्वताप्रदाय नमः, आश्रिताखिलधात्रे नमः, शोरघ्नाय नमः, लोकनाशनाय नमः, लोकनाशनाय नमः, अनन्तमूर्तये नमः, अनन्ताय नमः, शिखण्डीकृतकेतनाय नमः, ॐ डम्भाय नमः, परमडम्भाय नमः, महाडम्भाय नमः, ॐ विशाखभे नमः, अनन्ताय नमः, कारणोद्भातदेगाय नमः, कारणातीतविग्रहाय नमः, अनीश्वराय नमः, अमृताय नमः, प्राणाय नमः, प्राणाय नमः, पराय नमः, वृद्धहन्त्रे नमः, विरघ्नाय नमः, रक्तश्यामलकलाय नमः, महते नमः, सुब्रह्मण्याय नमः, गुहाय नमः, ॐ गुण्याय नमः, ब्रह्मण्याय नमः, वंशवृत्तिकराय नमः, वेदवेद्याय नमः, अक्षयबलप्रदाय नमः, वल्लीदेवसेनासमेत षण्मुख सुब्रह्मण्यस्वामिने नमो नमः। नानाविद्यापरिमलपत्रपुष्पाणि समर्पयामि, धूपदीपार्थं पुष्पाणि समर्पयामि, निवेदयामि। निजമായ नैवेद्यं खलु? Sorry. எனக்கு உங்களை டிலே பண்ணிட்டேனுங்கிறதுனால நான் கொஞ்சம் அதுக்காக பார்த்தேன். முற்றோதல் இருக்கு, அது வேறு 1 or 2 hours ஆகுங்க. அப்படியே அஞ்சு மணி ஆயிடுச்சு. பாக்கி அப்புறம் முற்றோதல் முடிஞ்சு பாக்கலாம். ஓ, அப்படி இருக்கா? सर्वममृतं महानिवेद्यं। समायुक्तं नागवल्ली कलेयूतं कस्तूरचूर्णं ताम्बूलं प्रतिगृह्यतां दुर्गालक्ष्मी नमः, षण्मुखसुब्रह्मण्यस्वामिने नमः, समस्तदेवताभ्यो नमः। कर्पूरताम्बूलं समर्पयामि, कर्पूरनीराञ्जनं दिव्यमङ्गलदीपं दर्शयामि। ॐ இருக்கா? கற்பூரம் இருக்கா? पुष्पं एता पुष्पवान् प्रजावान् पुष्पवान् भवति इन्दमावापां पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवति एवं वेदा योपां वेदोत्तमं समर्पयामि। हिरण्यगर्भसमो तदाग्रे बुधस्य जातपतिरेका आसीत् सदाधारपृथिवीं ज्यां कस्मै देवशां सुवर्णपुष्पं समर्पयामि। समस्त राजोपचार षोडशोपचार भक्त्योपचार श्रद्धोपचार नित्योपचार वेदोपचार पूजान् समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि ललितां हादुर्गुन्दरी सर्वं ॐ तत्सद् ब्रह्मा सर्वे जनाः सुखिनो भवन्तु। அப்புறம் இதுக்கு காமிச்சு அப்புறம் காமிப்பேன் ஒரு ஆரத்தி உண்டு இல்லையா, அப்போ காமிச்சு இது இப்படியே காமிப்பேன். சரி அவ்வளோதான். தீபமா தீபம் பாட்டு இருக்கட்டுமே, நீங்கள் இதுதான் சொல்ல போகிறேன், நீங்கள் முத்தோல் தானே பண்ண போகிறேன், அது பாட்டு இருக்கட்டுமே, அது பாட்டு என்ன பார்க்க வேண்டாம், பார்க்கட்டும் இதுவாக அதே என்ன பூஜை ஆயிடுச்சு. சரி அதான் கண்ணா ஓ அதெல்லாம் இருக்கும். அது என்ன பண்ணும், இதை இழுக்குமோ, புகையை இழுத்துருமா? எங்க என்ன பண்ணும், இழுத்து எங்க போவோம்? ஃபில்டர் இருக்கு. ஓகே நானே வந்துட்டேன். ஆமாண்டியா, அவன் பிஸியாக இருக்கான். பிஸி. சௌரியமாக இருக்குன்னா மலை ஏற்றுங்கோ, இல்லை அப்படியே இருந்து நீங்கள் சொல்கிறது whichever is convenient for you. சேஃப்டியா அப்படியே அப்படியே இந்த பக்கமா ஒரு ஓரமா வச்சுடலாமா? ஓரமா அப்படி எடுத்து வச்சுடுறீங்களா? ஒரே ட்ரீல வச்சுருங்க. ஓகே, அதாவது ஒத்தரா வாங்கி வைங்கோ, விளக்கை பிடிச்சுட்டு எடுத்துன்னு வாங்க, தட்டையும் விளக்கையும், மேலே விளக்கு கீழே தட்டு, அப்படி பிடிங்க, மேலே தட்டு கீழே விளக்கு, அந்த பெரிய விளக்கெல்லாம் தட்டில் ஒரு விளக்கு ஒரு கையில் பிடிச்சிக்கோங்க, தண்டில் அப்படி கொடுங்க, அதான் ரிஸ்க் இல்லாமல் இருக்கும். குங்குமம் பாக்கெட்டை கொடுங்க, யூஸ் பண்ணாத குங்குமம்லாம் அதில் போட்டுருவாங்க. வீட்டுக்கு போகும்போது எடுத்துட்டு போய் அங்க அப்படியே ஏத்திட்டு அப்புறம் அப்படியே சாமி. என்னாச்சு? இந்த அளவுக்கு எப்படியோ பார்த்தீங்களா? அந்த டைமுக்கு எப்படி இருக்கீங்க? Nice, nice, nice. வாங்கோ வாங்க. ஒரு ரவுண்ட் டீ ஏதாவது எடுத்துக்கலாம் எல்லாருமே. ஆமா. Plate. இந்த லைட் சரி மாமி. ஆமா. சரி இங்க வா, நீ வச்சு. பூவெல்லாம் எடுத்து வச்சுக்கோங்க. சட்னி போட அந்த ஸ்வீட்டையும் வச்சுக்கணும். இந்தா, இந்தா, ஸ்பூன் கூட. நேரா. நீங்க நான் ஏதாச்சும் அவங்க நேஷ்வா நாங்கெல்லாம் கோயில்ல எல்லாம் ரெகுலரா மீட் பண்ணா நேஷ்வா கோயிலுக்கு மீட் பண்ணலாம். அப்படியே இருக்கு பாரு, அழகா எடு. பாரு, எல்லாம் விளக்கெல்லாம் இருக்கு பாரு, பியூட்டிஃபுல். குங்குமம் குங்குமம். அங்கிள் வேலை கொடுத்துருக்காரு உனக்கு. I think we might be able to plug into the home theater. புரியல என்னது? Home theater. வேணாம் வேணாம், ப்ளீஸ் ப்ளீஸ் வேண்டாம். 5.1. பின்னாடி விளக்கு இப்படி வா, இந்த பக்கம். 5.1 surround sound. நான் வந்து அங்க பின்னாடி உட்காந்து பாடணும், ஆனா சத்தமா கேட்கணும். Perfect. I like this. பத்தியே பரவாயில்ல. சாமியா. இதுக்கெல்லாம் 4 தடவை 5 தடவை கதை கதையா சொல்லுவோம். உங்களை எதாவது சொல்ல முடியுமா? அது எங்க சொல்லிட்டு நான் என்ன பண்றது? லிங்கிங் லைட்ஸ் ஆஃப் பண்ணுது. அது எப்படி பண்றது எனக்கு சொல்லி கொடுங்க அதே மாதிரி. ரஞ்சனா, இல்ல இல்ல இல்ல, அதெல்லாம் ரோடு மீதி அதே வீட்டை யார் பண்ணிருக்கீங்களா? அவங்க கோயில் அடிக்கடி பண்ணிட்டு இருக்காங்க. நான் போட்டு போறேன். ரொம்ப நல்லா இருக்கு. நீங்க தானே முடிஞ்ச நினைச்சே விளக்கு இது ப்ளூடூத்ல இருக்கு. இல்ல இதுல காமிங்க வந்துருச்சா? ஓகே. ஸோ இன்புட் ஆக்ஸ் பண்ணுங்க. லைட்டுக்கு ப்ரெஸ் பண்ணி ஹோல்ட் பண்ணா மாத்திட்டேன். இது வரைக்கும் மோட் பட்டன். ஓகே. அதுல திருவாதிரை மாதிரி இருக்கு. கோயிலுக்கு வந்துடலாம். சார் அங்க உட்காந்து பண்றதுலாம் ஹோம் தியேட்டர். 5.1. வேண்டாம், இங்கே இங்கே உட்காந்து பண்ணுவோம். அதே மாதிரி எனக்கு இந்த ஸ்பேஸ் எனக்கு ஓப்பன் பண்ணி கொடுங்க. கிளியர் பண்ணிட்டேன். நம்ம என்ன பொறுத்த கண்டிப்பா. முதல்ல வந்த பொழுது ஹைலைட் பண்ணாங்க. பிப்ரவரி வந்து குளிர் அப்படின்னு. அப்புறம் நான் சொன்னேன், பார்க்க வேண்டிய சம்பந்தம். குறைஞ்சு போயிடும். அடியில லேக் நேம். நல்ல.